ओम गणेशाय नमः। आज आप दिव्य गणेश पंजर महासुरक्षा कवच श्रवण करने वाले हैं। इस कवच को श्रवण करने मात्र से बड़ी बाधा दूर हो जाती है। धन सौभाग्य की प्राप्ति होती है। सभी प्रकार की नकारात्मक ऊर्जा का नाश होता है। शत्रु प्रेत और तंत्र का संहार होता है। रोग दोष शोक और कष्ट से मुक्ति मिलती है। गणेश भगवान की कृपा प्राप्त होती है। इस दिव्य कवच को नित्य श्रवण करें। प्रयास करें कि इस कवच का कम से कम एक पाठ अवश्य कर पाएं। सभी संकट और विघ्न दूर हो जाएंगे। सुनते रहिए दिव्य कवच। महादेवी गणेशस्य वरदस्य महात्मनः कवचं ते प्रवक्ष्यामि वज्रपञ्जरकाभिधं विनियोगः। ॐ अस्य श्रीमहागणपति वज्रपञ्जरकवचस्य श्रीभैरवऋषिः गायत्रं छन्दः श्रीमहागणपतिदेवता बीजं ह्रीं शक्तिः कुरु कीलकं वज्रविद्यादि सिद्ध्यर्थे श्रीमहागणपतिः वज्रपञ्जर कवच पाठे विनियोगः। ऋष्यादिन्यासः श्रीभैरवऋषये नमः शिरसे गायत्र छन्दसे नमः मुखे श्रीमहागणपतिदेवतायै नमः हृदि बीजाय नमः गुह्ये ह्रीं शक्तये नमः नाभौ कुरु कीलकाय नमः पादयोः वज्रविद्यादिसिद्ध्यर्थे महागणपति वज्रपञ्जर कवच पाठे विनियोगाय सर्वाङ्गे। गणपति ध्यानं विघ्नेशं विश्ववन्द्यं सुविपुलयशसं लोकरक्षा प्रदक्षं साक्षात् सर्वापदासु प्रशमन सुमतिं पार्वती प्राणसूनुं प्रायः सर्वसुरेन्द्रैः ससुरमुनिगणैः साधकैः पूज्यमानं कारुण्येनानन्तरायामितभयशमनं विघ्नराजं नमामि। ॐ श्रीं ह्रीं गं शिरः पातु महागणपतिः प्रभुः विनायको ललाटं मे विघ्नराजो भ्रुवौ मम पातु नेत्रे गणाध्यक्षो नासिकां मे गजाननः श्रुति मे वतु हेरम्भो गण्डौ मे मोदकासनः द्वैमातुरो मुखं पातु चाधरौ पात्वरिन्दमः दन्तान् ममैकदन्तो व्याद् वक्रतुण्डो वताद्रसां गाङ्गेयो मे गलं पातु स्कन्धौ सिंहासनो वतु विघ्नान्तको भुजौ पातु हस्तौ मूषकवाहनः ऊरू ममावतान्नित्यं देवस्त्रीपुरघातनः हृदयं मे कुमारो व्याज्जयन्तः पार्श्वयुगमकं प्रद्युम्नो मे वतात्पृष्ठं नाभिं शङ्करनन्दनः कटिं नन्दिगणः पातु शिशनं वीरेश्वरो वतु मेढ्रे मे वतु सौभाग्यो रङ्गिरीटी च गुह्यकं विराटको वतादूरु जानु मे पुष्पदन्तकः जङ्घे मम विकर्तव्यागुल्फावन्तगणो वतु पादौ चित्तगणः पातु पादाघोलोहितो वतु पादपृष्ठं सुन्दरो व्यादौ पुराढ्यो वपुर्मम विचारो जठरं पातु भूतानि चोग्ररूपकः शिरसः पादपर्यन्तं वपुः सप्तगणो वतु पादादिमूर्धपर्यन्तं वपुः पातु विनर्तकः विस्मारितं तु यतस्थानं गणेशस्तत् सदा वतु पूर्वे मां ह्रीं करालोऽव्याग्नेये विकरालकः दक्षिणे पातु संहारो नैऋत्येरूरु भैरवः पश्चिमे मां महाकालो वायौ कालाग्निभैरवः उत्तरे मां सितास्यो व्यादेशान्यां सितात्मकः प्रभाते शतपत्र
सहस्रास्तु मध्यमे दन्तमालादिनान्तेभ्यः निशिपात्रं सदावतु कलशो मां निशीथेभ्यः ईशान्ते परशुस्तथा सर्वत्र सर्वदा पातु शङ्खयुगमं च मद्वपुः ॐ ॐ राजकुले ह्रौं ह्रौं रणभये ह्रीं ह्रीं कुद्दूते वतात श्रीं श्रीं शत्रुग्रहे सतौं जलभये क्लीं क्लीं वनान्ते वतु ग्लौं ग्लूं ग्लैं ग्लुं गुं सत्त्वभीतिषु महाव्याध्यार्तिषु ग्लौं गं ग्रौं नित्यं यक्षपिशाचभूतफणिषु ग्लौं गं गणेषु वतु फलश्रुतिः इतीदं कवचं गुह्यं शर्वतन्त्रेषु गोपितं वज्रपञ्जरनामानं गणेशस्य महात्मनः अङ्गभूतं मनुमयं शरवाचारैकसाधनं विनानेन न सिद्धिः स्यात् पूजनस्य जपस्य च तस्मात्तु कवचं पुण्यं पठेद्वाद्धारयेत् सदा तस्य सिद्धिर्महादेवी करस्था पारलौकिकी यं यं कामयते कामं तं तं प्राप्नोति पाठतः अर्धरात्रे पठेन्नित्यं सर्वाभीष्टफलं लभेत् इति गुह्यं सुकवचं महागणपतेः प्रियं सर्वसिद्धिमयं दिव्यं गोपयेत परमेश्वरी इति श्रीरुद्रयामले श्रीमहागणपति वज्रपञ्जरकवचं सम्पूर्णं श्रीगणपत्यार्पणमस्तु ॐ गङ्गणपतये नमः ॐ गङ्गणपतये नमः ॐ गङ्गणपतये नमः ॐ महादेवी गणेशस्य वरदस्य महात्मनः कवचं ते प्रवक्ष्यामि वज्रपञ्जरकाभिधं विनियोगः ॐ अस्य श्रीमहागणपति वज्रपञ्जरकवचस्य श्रीभैरवऋषिः गायत्रं छन्दः श्रीमहागणपतिदेवता गं बीजं ह्रीं शक्तिः कुरु कुरु कीलकं वज्रविद्यादिसिद्ध्यर्थे श्रीमहागणपतिः वज्रपञ्जरकवचपाठे विनियोगः ऋष्यादिन्यासः श्रीभैरवऋषये नमः शिरसि गायत्र छन्दसे नमः मुखे श्रीमहागणपतिदेवतायै नमः हृदि गं बीजाय नमः गुह्ये ह्रीं शक्तये नमः नाभौ कुरु कुरु कीलकाय नमः पादयोः वज्रविद्यादिसिद्ध्यर्थे महागणपति वज्रपञ्जरकवचपाठे विनियोगाय सर्वाङ्गे गणपतिध्यानं विघ्नेशं विश्ववन्द्यं सुविपुलयशसं लोकरक्षाप्रदक्षं साक्षात् सर्वापदासु प्रशमनसुमतिं पार्वती प्राणसूनुं प्रायः सर्वसुरेन्द्रैः ससुरमुनिगणैः साधकैः पूज्यमानं कारुण्येनानन्तरायामितभयशमनं विघ्नराजं नमामि ॐ श्रीं ह्रीं गं शिरः पातु महागणपतिः प्रभुः विनायको ललाटं मे विघ्नराजो भ्रुवौ मम पातु नेत्रे गणाध्यक्षो नासिकां मे गजाननः श्रुति मे वतु हेरम्भो गण्डौ मे मोदकासनः द्वैमातुरो मुखं पातु चाधरौ पात्वरिन्दमः दन्तान् ममैकदन्तो
स्याद् वक्रतुण्डो वताद्रसाम् गाङ्गेयो मे गलं पातु स्कन्धौ सिंहासनो बतु विघ्नान्तको भुजौ पातु हस्तौ मूषकवाहनः ऊरू ममावतान्नित्यं देवस्त्रीपुरघातनः हृदयं मे कुमारोऽव्याज्जयन्तः पार्श्वयुगमकम् प्रद्युम्नो मे वतात्पृष्ठं नाभिं शङ्करनन्दनः कटिं नन्दिगणः पातु शिशनं वीरेश्वरो बतु मेढ्रे मे बतु सौभाग्यो रङ्गिरीटी च गुह्यकम् विराटको वतादूरु जानु मे पुष्पदन्तकः जङ्घे मम विकर्तोऽव्यात् उल्फावन्तगणो बतु पादौ चित्तगणः पातु पादाघो लोहितो बतु पादपृष्ठं सुन्दरोऽव्यादौ पुराढ्यो वपुर्मम विचारो जठरं पातु भूतानि चोग्ररूपकः शिरसः पादपर्यन्तं वपुः सप्तगणो बतु पादादिमूर्धपर्यन्तं वपुः पातु विनर्तकः विस्मारितं तु यतस्थानं गणेशस्तत् सदा बतु पूर्वे मां ह्रीं करालोऽव्याग्नेये विकरालकः दक्षिणे पातु संहारो नैऋत्येरूरु भैरवः पश्चिमे मां महाकालो वायौ कालाग्निभैरवः उत्तरे मां सितास्यो व्यादेशान्यामसितात्मकः प्रभाते शतपत्रोऽव्यासहस्रास्तु मध्यमे दन्तमालादिनान्ते निशे पात्रं सदा बतु कलशो मां निशीथे शान्ते परशुस्तथा सर्वत्र सर्वदा पातु शङ्खयुगमं च मद्वपुः ॐ राजकुलेर्हौं ह्रौं रणभये ह्रीं ह्रीं कुद्दूते वतात् श्रीं श्रीं शत्रुग्रहे सतौं जलभये ह्रीं क्लीं वनान्ते बतु ग्लौं ग्लूं ग्लैं ग्लुं गुं सत्त्वभीतिषु महाव्याध्यार्तिषु ग्लौं गं ग्रौं नित्यं यक्षपिशाच भूतफणिषु ग्लौं गं गणेषु बतु फलश्रुतिः इतीदं कवचं गुह्यं सर्वतन्त्रेषु गोपितं वज्रपञ्जरनामानं गणेशस्य महात्मनः अङ्गभूतं मनुमयं सर्वाचारैकसाधनं विनानेन न सिद्धिः स्यात् पूजनस्य जपस्य च तस्मात्तु कवचं पुण्यं पठेद्वाद्धारयेत् सदा तस्य सिद्धिर्महादेवी करस्था पारलौकिकी यं यं कामयते कामं तं तं प्राप्नोति पाठतः अर्धरात्रे पठेन्नित्यं सर्वाभीष्टफलं लभेत् इति गुह्यं सुकवचं महागणपतेः प्रियं सर्वसिद्धिमयं दिव्यं गोपयेत परमेश्वरी इति श्रीरुद्रयामले श्रीमहागणपति वज्रपञ्जरकवचं सम्पूर्णं श्रीगणपत्यार्पणमस्तु ॐ गङ्गणपतये नमः ॐ गङ्गणपतये नमः ॐ गङ्गणपतये नमः ॐ महादेवी गणेशस्य वरदस्य महात्मनः कवचं ते प्रवक्ष्यामि वज्रपञ्जरकाभिधं विनियोगः ॐ अस्य श्रीमहागणपति वज्रपञ्जरकवचस्य श्रीभैरवऋषिः गायत्रं छन्दः श्रीमहागणपतिदेवता बीजं ह्रीं शक्तिः कुरु कीलकं वज्रविद्यादिसिद्ध्यर्थे श्रीमहागणपतिः वज्रपञ्जरकवचपाठे विनियोगः ऋष्यादिन्यासः श्रीभैरवऋषये नमः
शिरसि गायत्र छन्दसे नमः मुखे श्रीमहागणपतिदेवतायै नमः हृदि गं बीजाय नमः गुह्ये ह्रीं शक्तये नमः नाभौ कुरु कीलकाय नमः पादयोः वज्रविद्यादिसिद्ध्यर्थे महागणपति वज्रपञ्जर कवच पाठे विनियोगाय सर्वाङ्गे गणपति ध्यानं विघ्नेशं विश्ववन्द्यं सुविपुलयशसं लोकरक्षा प्रदक्षं साक्षात् सर्वापदासु प्रशमन सुमतिं पार्वती प्राणसूनुं प्रायः सर्वसुरेन्द्रैः ससुरमुनिगणैः साधकैः पूज्यमानं कारुण्येनानन्तरायामितभयशमनं विघ्नराजं नमामि। ॐ श्रीं ह्रीं गं शिरः पातु महागणपतिः प्रभुः विनायको ललाटं मे विघ्नराजो भ्रुवौ मम पातु नेत्रे गणाध्यक्षो नासिकां मे गजाननः श्रुति मे बतु हेरम्भो गण्डौ मे मोदकासनः द्वैमातुरो मुखं पातु चाधरौ पात्वरिन्दमः दन्तान् ममैकदन्तो व्याद् वक्रतुण्डो वताद्रसां गाङ्गेयो मे गलं पातु स्कन्धौ सिंहासनो बतु विघ्नान्तको भुजौ पातु हस्तौ मूषकवाहनः ऊरू ममावतान्नित्यं देवस्त्रीपुरघातनः हृदयं मे कुमारो व्याज्जयन्तः पार्श्वयुगमकं प्रद्युम्नो मे वतात्पृष्ठं नाभिं शङ्करनन्दनः कटिं नन्दिगणः पातु शिशनं वीरेश्वरो बतु मेढ्रे मे बतु सौभाग्यो रङ्गिरीटी च गुह्यकं विराटको बतादूरु जानु मे पुष्पदन्तकः जङ्घे मम विकर्तोऽव्यागुल्फावन्तगणो बतु पादौ चित्तगणः पातु पादाघो लोहितो बतु पादपृष्ठं सुन्दरो व्यादौ पुराढ्यो वपुर्मम विचारो जठरं पातु भूतानि चोग्ररूपकः शिरसः पादपर्यन्तं वपुः सप्तगणो बतु पादादिमूर्धपर्यन्तं वपुः पातु विनर्तकः विस्मारितं तु यतस्थानं गणेशस्तत् सदा बतु पूर्वे मां ह्रीं करालोऽव्याग्नेये विकरालकः दक्षिणे पातु संहारो नैऋत्येरूरु भैरवः पश्चिमे मां महाकालो वायौ कालाग्निभैरवः उत्तरे मां सितास्यो व्यादेशान्यामसितात्मकः प्रभाते शतपत्रो व्यासहस्रास्तु मध्यमे दन्तमालादिनान्ते निशे पात्रं सदा बतु कलशो मां निशीथे निशान्ते परशुस्तथा सर्वत्र सर्वदा पातु शङ्खयुगमं च मद्वपुः ॐ राजकुलेर्हौं ह्रौं रणभये ह्रीं ह्रीं कुद्दूते वतात श्रीं श्रीं शत्रुग्रहे सतौं जलभये क्लीं क्लीं वनान्ते बतु ग्लौं ग्लूं ग्लैं ग्लूं गुं सत्त्वभीतिषु महाव्याध्यार्तिषु ग्लौं गं ग्रौं नित्यं यक्षपिशाचभूतफणिषु ग्लौं गं गणेषु बतु फलश्रुतिः इतीदं कवचं गुह्यं सर्वतन्त्रेषु गोपितं वज्रपञ्जरनामानं गणेशस्य महात्मनः अङ्गभूतं मनुमयं सर्वाचारैकसाधनं विनानेन न सिद्धिः स्यात् पूजनस्य जपस्य च तस्मात्तु कवचं पुण्यं पठेद्वाद्धारयेत् सदा तस्य सिद्धि
सिद्धिर्महादेवी करस्था पारलौकिकी यं यं कामयते कामं तं तं प्राप्नोति पाठतः अर्धरात्रे पठेन् नित्यं सर्वाभीष्टफलं लभेत् इति गुह्यं सुकवचं महागणपतेः प्रियं सर्वसिद्धिमयं दिव्यं भूपयेत परमेश्वरी इति श्रीरुद्रयामले श्रीमहागणपति वज्रपञ्जरकवचं सम्पूर्णं श्रीगणपत्यार्पणमस्तु। ॐ गङ्गणपतये नमः। ॐ गङ्गणपतये नमः। ॐ गङ्गणपतये नमः। ॐ महादेवी गणेशस्य वरदस्य महात्मनः कवचं ते प्रवक्ष्यामि वज्रपञ्जरकाभिधं विनियोगः। ॐ अस्य श्रीमहागणपति वज्रपञ्जरकवचस्य श्रीभैरवऋषिः गायत्रं छन्दः श्रीमहागणपतिदेवता बीजं ह्रीं शक्तिः कुरु कीलकं वज्रविद्यादिसिद्ध्यर्थे श्रीमहागणपतिः वज्रपञ्जरकवचपाठे विनियोगः। ऋष्यादिन्यासः श्रीभैरवऋषये नमः शिरसे गायत्र छन्दसे नमः मुखे श्रीमहागणपतिदेवतायै नमः हृदि बीजाय नमः गुह्ये ह्रीं शक्तये नमः नाभौ कुरु कीलकाय नमः पादयोः वज्रविद्यादिसिद्ध्यर्थे महागणपति वज्रपञ्जरकवचपाठे विनियोगाय सर्वाङ्गे गणपतिध्यानं विघ्नेशं विश्ववन्द्यं सुविपुलयशसं लोकरक्षाप्रदक्षं साक्षात् सर्वापदासु प्रशमनसुमतिं पार्वती प्राणसूनुं प्रायः सर्वसुरेन्द्रैः ससुरमुनिगणैः साधकैः पूज्यमानं कारुण्येनानन्तरायामितभयशमनं विघ्नराजं नमामि। ॐ श्रीं ह्रीं गं शिरः पातु महागणपतिः प्रभुः विनायको ललाटं मे विघ्नराजो भ्रुवौ मम पातु नेत्रे गणाध्यक्षो नासिकां मे गजाननः श्रुति मे बतु हेरम्भो गण्डौ मे मोदकासनः द्वैमातुरो मुखं पातु चाधरौ पात्वरिन्दमः दन्तान् ममैकदन्तो व्याद् वक्रतुण्डो वताद्रसां गाङ्गेयो मे गलं पातु स्कन्धौ सिंहासनो बतु विघ्नान्तको भुजौ पातु हस्तौ मूषकवाहनः ऊरू ममावतान्नित्यं देवस्त्रीपुरघातनः हृदयं मे कुमारो व्याज्जयन्तः पार्श्वयुगमकं प्रद्युम्नो मे वतात्पृष्ठं नाभिं शङ्करनन्दनः कटिं नन्दिगणः पातु शिशनं वीरेश्वरो बतु मेढ्रे मे बतु सौभाग्यो रङ्गिरीटी च गुह्यकं विराटको वतादूरु जानु मे पुष्पदन्तकः जङ्घे मम विकर्तोऽव्यागुल्फावन्तगणो बतु पादौ चित्तगणः पातु पादाघोलोहितो बतु पादपृष्ठं सुन्दरो व्यादौ पुराढ्यो वपुर्मम विचारो जठरं पातु भूतानि चोग्ररूपकः शिरसः पादपर्यन्तं वपुः सप्तगणो बतु पादादिमूर्धपर्यन्तं वपुः पातु विनर्तकः विस्मारितं तु यतस्थानं गणेशस्य
तत सदा बतु पूर्वे मां ह्रीं करालोऽभ्याग्नेये विकरालकः दक्षिणे पातु संहारो नैऋत्येरुरुभैरवः पश्चिमे मां महाकालो वायौ कालाग्निभैरवः उत्तरे मां सितास्यो व्यादेशान्यामसितात्मकः प्रभाते शतपत्रोऽभ्या सहस्रास्तु मध्यमे दन्तमालादिनान्ते निशि पात्रं सदा बतु कलशो मां निशीथेभ्यः ईशान्ते परशुस्तथा सर्वत्र सर्वदा पातु शङ्खयुगमं च मद्वपुः ॐ राजकुले ह्रौं ह्रौं रणभये ह्रीं ह्रीं कुद्दूते वतात श्रीं श्रीं शत्रुग्रहे सतौं जलभये ह्रीं क्लीं वनान्ते बतु ग्लौं ग्लूं ग्लैं ग्लुं गुं सत्त्वभीतिषु महाव्याध्यार्तिषु ग्लौं गं ग्रौं नित्यं यक्षपिशाच भूतफणिषु ग्लौं गं गणेषु बतु फलश्रुतिः इतीदं कवचं गुह्यं सर्वतन्त्रेषु गोपितं वज्रपञ्जरनामानं गणेशस्य महात्मनः अङ्गभूतं मनुमयं सर्वाचारैकसाधनं विनानेन न सिद्धिः स्यात् पूजनस्य जपस्य च तस्मात्तु कवचं पुण्यं पठेद्वाद्धारयेत् सदा तस्य सिद्धिर्महादेवी करस्था पारलौकिकी यं यं कामयते कामं तं तं प्राप्नोति पाठतः अर्धरात्रे पठेन्नित्यं सर्वाभीष्टफलं लभेत् इति गुह्यं सुकवचं महागणपतेः प्रियं सर्वसिद्धिमयं दिव्यं गोपयेत परमेश्वरी इति श्रीरुद्रयामले श्रीमहागणपति वज्रपञ्जरकवचं सम्पूर्णं श्रीगणपत्यार्पणमस्तु ॐ गङ्गणपतये नमः ॐ गङ्गणपतये नमः ॐ गङ्गणपतये नमः ॐ महादेवी गणेशस्य वरदस्य महात्मनः कवचं ते प्रवक्ष्यामि वज्रपञ्जरकाभिधं विनियोगः ॐ अस्य श्रीमहागणपति वज्रपञ्जरकवचस्य श्रीभैरवऋषिः गायत्रं छन्दः श्रीमहागणपतिदेवता गं बीजं ह्रीं शक्तिः कुरु कुरु कीलकं वज्रविद्यादिसिद्ध्यर्थे श्रीमहागणपतिः वज्रपञ्जरकवचपाठे विनियोगः ऋष्यादिन्यासः श्रीभैरवऋषये नमः शिरसि गायत्र छन्दसे नमः मुखे श्रीमहागणपतिदेवतायै नमः हृदि गं बीजाय नमः गुह्ये ह्रीं शक्तये नमः नाभौ कुरु कुरु कीलकाय नमः पादयोः वज्रविद्यादिसिद्ध्यर्थे महागणपति वज्रपञ्जरकवचपाठे विनियोगाय सर्वाङ्गे गणपतिध्यानं विघ्नेशं विश्ववन्द्यं सुविपुलयशसं लोकरक्षाप्रदक्षं साक्षात् सर्वापदासु प्रशमनसुमतिं पार्वती प्राणसूनुं प्रायः सर्वसुरेन्द्रैः ससुरमुनिगणैः साधकैः पूज्यमानं कारुण्येनानन्तरायामितभयशमनं विघ्नराजं नमामि ॐ श्रीं ह्रीं गं शिरः पातु महागणपतिः प्रभुः विनायको ललाटं मे विघ्नराजो भ्रुवौ मम पातु नेत्रे गणाध्यक्षो नासिकां मे गजाननः श्रुति मे बतु
हेरम्भो गण्डौ मे मोदकासनः द्वैमातुरो मुखं पातु चाधरौ पात्वरिन्दमः दन्तान् ममैकदन्तोऽभ्याद् वक्रतुण्डो वताद्रसाम् गाङ्गेयो मे गलं पातु स्कन्धौ सिंहासनो बतु विघ्नान्तको भुजौ पातु हस्तौ मूषकवाहनः ऊरू ममावतान्नित्यं देवस्त्रीपुरघातनः हृदयं मे कुमारोऽभ्याज्जयन्तः पार्श्वयुगमकम् प्रद्युम्नो मे वतात्पृष्ठं नाभिं शङ्करनन्दनः कटिं नन्दिगणः पातु शिशनं वीरेश्वरो बतु मेढ्रे मे बतु सौभाग्यो रङ्गिरीटी च गुह्यकम् विराटको वतादूरु जानु मे पुष्पदन्तकः जङ्घे मम विकर्तोऽभ्यात् उल्फावन्तगणो बतु पादौ चित्तगणः पातु पादाघोलोहितो बतु पादपृष्ठं सुन्दरोऽभ्याद् पुराढ्यो वपुर्मम विचारो जठरं पातु भूतानि चोग्ररूपकः शिरसः पादपर्यन्तं वपुः सप्तगणो बतु पादादिमूर्धपर्यन्तं वपुः पातु विनर्तकः विस्मारितं तु यतस्थानं गणेशस्तत् सदा बतु पूर्वे मां ह्रीं करालोऽभ्याग्नेये विकरालकः दक्षिणे पातु संहारो नैऋत्येरूरु भैरवः पश्चिमे मां महाकालो वायौ कालाग्निभैरवः उत्तरे मां सितास्यो व्यादेशान्यामसितात्मकः प्रभाते शतपत्रोऽभ्यात् सहस्रास्तु मध्यमे दन्तमालादिनान्तेभ्यः निशि पात्रं सदा बतु कलशो मां निशीथेभ्यः ईशान्ते परशुस्तथा सर्वत्र सर्वदा पातु शङ्खयुगमं च मद्वपुः ॐ राजकुलेर्हौं ह्रौं रणभये ह्रीं ह्रीं कुद्दूते वतात् श्रीं श्रीं शत्रुग्रहे सतौं जलभये ह्रीं क्लीं वनान्ते बतु ग्लौं ग्लूं ग्लैं ग्लुं गुं सत्त्वभीतिषु महाव्याध्यार्तिषु ग्लौं गं ग्रौं नित्यं यक्षपिशाच भूतफणिषु ग्लौं गं गणेषु बतु फलश्रुतिः इतीदं कवचं गुह्यं सर्वतन्त्रेषु गोपितं वज्रपञ्जरनामानं गणेशस्य महात्मनः अङ्गभूतं मनुमयं सर्वाचारैकसाधनं विनानेन न सिद्धिः स्यात् पूजनस्य जपस्य च तस्मात्तु कवचं पुण्यं पठेद्वाद्धारयेत् सदा तस्य सिद्धिर्महादेवी करस्था पारलौकिकी यं यं कामयते कामं तं तं प्राप्नोति पाठतः अर्धरात्रे पठेन्नित्यं सर्वाभीष्टफलं लभेत् इति गुह्यं सुकवचं महागणपतेः प्रियं सर्वसिद्धिमयं दिव्यं गोपयेत परमेश्वरी इति श्रीरुद्रयामले श्रीमहागणपति वज्रपञ्जरकवचं सम्पूर्णं श्रीगणपत्यार्पणमस्तु ॐ गङ्गणपतये नमः ॐ गङ्गणपतये नमः ॐ गङ्गणपतये नमः।